గోదావరి అందాలు, కొబ్బరి చెట్ల సుమనోహరాలు, కోనసీమ అందాలు, కొబ్బరి తోట మధ్యలో వరి పొలాలు, ఈ మధ్యలో మా ప్రయాణాలు, అంతర్వేది, తిరునాళ్ళు, మా గీతా పఠనాలు. అది ఆపాలన్నా ఫోను, మనం గీత చదువుకుందాం ఒకసారి. పుచ్చుకున్నానా? हरि ओम श्रीकृष्ण परब्रह्मणे नमः. श्रीमद्भगवद्गीता अध द्वादशोऽध्यायः भक्तियोगः. अर्जुन उवाच, एवं सततयुक्ताय भक्तास्त्वां पर्युपासते, ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्रीभगवान् उवाच, मय्या वेश्यमनो एवं युक्ता उपासते, श्रद्धया परयोपेत ते मे युक्तमामताः. ये त्वक्षरम निर्देश्यम अव्यक्तम परिभाषते, सर्वत्रकम चिंतन च कोटस्थम जनंद्रुवम सन्नियम यंज ग्रामम सर्वत्र संबुद्धयः. ये प्राप्नुवन्ति मामेव सर्वभूत हिते रताः. क्लेशोदगतरस्तेषाम् अव्यक्तासक्त चेतसाम् अव्यक्ता हि गति दुःखम् देहवद्भिरवाप्यते. यद् सर्वाणि कर्माणि वैसंज्ञस्य मत्पराः, अनन्येनैव योगेन महान् ध्यायन्त उपासते. तेषामहं समुद्धत्त तु संसार सागरात् भवामि न चिरात्मार्थ. मय्या वेशचेतसां मय्ये उमनादत्स्व मयि बुद्धिं निवेशय. निवशिष्यसि मय्येव अतोऽर्धं न संशयः. अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम्. अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय. अभ्यासेऽप्य समर्थोऽसि मत्कर्म परमो भव. मदर्धमपि कर्माणि कुर्वन् सिद्धिमहोप्सि. अदैतादप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः. सर्वकर्मफलत्यागः ततः कुरु यथात्मवान्. श्रेयो हि ज्ञानमभ्यासात् ध्यानाध्यानं विशिष्यते. ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च. निर्ममो निरहङ्कारः समदुःखसुखक्षमी. सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः. मय्यर्पितमनोबुद्धि यो मद्भक्तसमेप्यः. यस्मान्नोदीते लोको लोकान्नोदीते चयः. हर्षामर्षभयोद्वेगै मुक्तो यस्य च मे प्रियः. अनपेक्षश्रुतिदक्षः उदासीनो गतव्यतः. सर्वारम्भपरित्यागी यो मद्भक्तसमे प्रियः. यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति. शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः. समश्यत्रोचमित्ते च तदा मानावमानयोः. शीतोष्णसुखदुःखेषु समसङ्गविभज्यतः. तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान्मे प्रियो नरः. ये तो धन्यामृतमिदं यदोक्तं पर्युपासते, श्रद्धदानामत्परम भक्तास्ते ते मे प्रियाः. ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः. हरिः ओं श्रीकृष्णपरब्रह्मणे नमः. श्रीमद्भगवद्गीता अध त्रयोदशोऽध्यायः क्षत्रक्षत्रज्ञविभागयोगः. श्रीभगवानुवाच, इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते, एतद्यो वेत्तं प्राहुः क्षेत्रज्ञ इति तद्विदः. जय श्रीमद्भगवद्गीता की जय. नारायण मोन्न थैंक यू वेरी मच. थैंक यू. हेलो. थैंक यू.